25 गुरवः। श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। बन्धुस्नेहं विजह्यां तव हि करुणया त्वय्युपावेशितात्मा सर्वं त्यक्त्वा चरेयं सकलमपि जगद्वीक्ष्य मायाविलासं नानात्वाद्भ्रान्तिजन्यात् सति खलु गुणदोषावबोधे विधिर्वा व्यासेधो वा कथं तौ त्वयि निहितमतेर्वीतवैषम्यबुद्धेः। क्षुत्तृष्णालोपमात्रे सततकृतधियो जन्तवः सन्त्यनन्तास्तेभ्यो विज्ञानवत्वात् पुरुष इह वरस्तज्जनिर्दुर्लभैव। तत्राप्यात्मात्मनः स्यात् सुहृदपि च रिपुर्यस्त्वयन्यस्तचेतास्तापोच्छित्तेरुपायं स्मरति स हि सुहृत् स्वात्मवैरी ततोऽन्यः। त्वत्कारुण्ये प्रवृत्ते क इव नहि गुरुर्लोकवृत्तेऽपि भूमन् सर्वाक्रान्तापि भूमिर्नहि चलति ततः सत्क्षमां शिक्षयेयम्। गृह्णीयामीश तत्त्वद्विषयपरिचयेऽप्यप्रसक्तिं समीरात् व्याप्तत्वं चात्मनो मे गगनगुरुवशाद्भातु निर्लेपता च। स्वच्छस्यां पावनोऽहं मधुर उदकवत् वह्निवन्मास्म गृह्णां सर्वान्नीनोऽपि दोषं तरुषु तमिव मां सर्वभूतेष्ववेयाम्। पुष्टिर्नष्टिः कलानां शशिनैव तनोर्नात्मनोऽस्तीति विद्यां तोया दिव्यस्तमार्ताण्डवदपि च तनुष्वेकतां त्वत्प्रसादात्। स्नेहात् व्याधास्तपुत्रप्रणयमृतकपोतायितो मास्म भुवं प्राप्तं प्राश्नन् सहेयक्षुधमपि शयुवत् सिन्धुवत् श्यामगाधः। मापप्तं योषिदादौ शिखिनिशलभवद्भृङ्गवत्सारभागी भूयासं किन्तु तद्वद्धनचयनवशान्माहमीश प्रणेशं। मा बध्यासं तरुण्या गज इव वशया नार्जयेयं धनौघं हर्तान्यस्तं हि माध्वी हर इव मृगवन्मामुहं ग्राम्यगीतैः। नात्या सज्येय भोज्ये झष इव बडिशे पिङ्गळावन्निराशः सुप्यां भर्तव्ययोगात् कुरर इव विभो सामिषोऽन्यैर्न हन्यै। वर्तेयत्यक्तमानः सुखमतिशिशुवन्निस्सहायश्चरेयं कन्याया एकशेषो वलय इव विभो वर्जितान्योन्यघोषः। त्वच्चित्तो नावबुद्ध्यै परमिषु कृदिवत्क्ष्माभृदायानघोषं गेहेष्वन्यप्रणीतेष्वहिरिव निवसान्युन्दुरोर्मन्दिरेषु। त्वय्येव त्वत्कृतं त्वं क्षपयसि जगदित्यूर्णनाभात् प्रतीयां त्वच्चिन्ता त्वत्स्वरूपं कुरुत इति दृढं शिक्षये पेशकारात्। विड्भस्मात्मा च देहो भवति गुरुवरो यो विवेकं विरक्तिं धत्ते सञ्चिन्त्यमानो मम तु बहुरुजा पीडितोऽयं विशेषात्। हि मे देहमोहं त्यज पवनपुराधीश यत्प्रेमहेतोर्गेहे। नित्ये कलत्रादिषु च विवशितास्त्वत्पदं विस्मरन्ति। सोऽयं वह्नेशुनो वा परमिह परतः साम्प्रतं चाक्षिकर्णत्वज्जिह्वात्या विकर्षन्त्यवशमत इतः कोऽपि न त्वत्पदाब्जे। दुर्वारो देहमोहो यदि पुनरधुना तर्हि निःशेषरोगान् हृत्वा भक्तिं दृढिष्ठां कुरु तव पदपङ्केरुहे पङ्कजाक्ष। नूनं नानाभवान्ते समधिगतमिमं मुक्तिदं विप्रदेहं क्षुद्रेहा हन्त मामा क्षिपविषयरसे पाहि मां मारुतेश।